एवं गुणं सकल विशेषेण विशिष्टायाम् अस्यां शुभदिदां शुक्रवारे शुभदिनाय स्मरणाय यजमानस्याः शुक्रवारे गलदेशरणमस्याः क्षेत्राणामस्य कुरुचि ग्रामनामधेयस्याः इति श्री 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 अन्नमार स्वामिनहाय चिन्नन्नन् पेरियन्नन् तंगाय आलयस्याः महा जीर्णोत्तरण महा कुम्भाभिषेकस्य आलयस्याः मुहूर्तकालेनः स्थलवृक्षाधिपत्ये स्थापनाधिपत्याः पूजां समयकरिष्याः आचार्यहाय इति श्री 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 ब्रह्मकष्टानायस्याः यजमानस्याः परिपूर्ण कृपाकटाक्षे शुक्रवारे शुभतिथि शुभ नक्षत्रे शुभ योग शुभ करण शुभ देवंकुण विशेष दिनाय शुभ दिनाय अस्मिन् अस्याः आलयस्याः अन्नमार स्वामिनः तंगायम्माள் अनुग्रह परिपूर्ण कृपा कटाक्षे आलयस्याः जीर्णोत्तर महा कुंभाभिषेक मुहूर्तकाल शुभ दिनाय सेनाः स्थापिताः स्थापयामि पूजयामि संकल्प प्रकारेण कुरुचि नगर